ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तद्धितेषु प्राग्द्वितीयप्रकरणे भवामः। प्रकरणस्यास्य पञ्चमः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् पञ्चमे पाठे तत्र वयं पठितवन्तः सर्वादौ न्यग्रोधस्य च केवलस्य इति सूत्रं। तत्र न्यग्रोधस्य च केवलस्य एतेन उक्तम् अस्य न वृद्धिः परन्तु ऐजागमः भवति इति अर्थः सूत्रस्य दृष्टः। तत्र उदाहरणं साधितम् अस्माभिः नैयग्रोधम् इति। तर्हि प्रकृते तदेव नाम प्रक्षादिभ्योऽण् इत्यनेन अणिपरतः आदिवृद्धिः प्राप्यमाणा आसीत्, परन्तु आदिवृद्धिं प्रबाध्य प्रकृते ऐजागमः प्रवृत्तः, नैयग्रोधम् इति साधितं। ततः परम् अस्माभिः सूत्रं पठितं जम्ब्वावा इति। एवं खलु तत्र जम्बू इत्यस्मात् शब्दात् फले नाम फलरूपे विकारे अणप्रत्ययः भवति इति तस्य अर्थः। जाम्बवम् इति रूपं साधितं। पक्षे तु तत्र ओरै नाम इत्यनेन ऐ प्रत्ययः भवति। जम्बूशब्दस्य उकारान्तत्वात् तस्य लुक् भवति। अतः नाम केन फले लुक् इत्यनेन, अतः जम्बू तद् ह्रस्वोनुपुंसके प्रातिपदिकस्य इत्यनेन लुकि सति फलम् इत्यस्य विशेषणत्वेन ह्रस्वः भवति, अतः जम्बू इति रूपं भवति इति अस्माभिः पठितं। तदनन्तरं तस्मात् जम्बू इति शब्दात् तत्र फलरूपविकारार्थः यः प्रत्ययः तस्य प्रत्ययस्य लुप् भवति, विकल्पेन भवति इति लुप् च इत्यनेन सूत्रेण उक्तम्। तत्र लुपि सति लुपियुक्तवद्व्यक्तिवचने इत्यनेन तत्र सूत्रेण युक्तवद्भावे सति तत्र जम्ब्वाः फलं जम्बूः इति भवति। नाम प्रकृतिवत् लिङ्गवचनं भवति, लिङ्गं वचनं च भवति इति अस्माभिः पठितं। ततः वार्तिकं तत्र पठितम् अस्माभिः, फलपाकशुषामुपसङ्ख्यानम् इति। नाम तत्र फलपाकेन शुष्यन्ति तत्र ये औषधिविशेषाः तादृशानामपि तत्र तेभ्यः तत्र फलविकारार्थे विहितस्य प्रत्ययस्य लुप् भवति इति वार्तिकस्य अर्थः। व्रीहयः मुद्गाः इत्यादीनि उदाहरणानि दृष्टानि। तदनन्तरं पुष्पमूलेषु बहुलम् इति पुनः वार्तिकमेकं पठितम्। एतेन अपि बहुलं लुप् विधीयते। विकारः पुष्परूपः अथवा मूलरूपः यदि तर्हि पुष्पार्थे गम्यमाने मूलार्थे च गम्यमाने विकारार्थकप्रत्ययस्य लुप् इति भवति। लुपः प्रयोजनं तु तदेव युक्तवद्भावः इति। तत्र मल्लिकायाः पुष्पं मल्लिका, जात्याः पुष्पं जाति, विदार्याः पुष्पं विदारी, इमानि रूपाणि क्रमशः दृष्टानि। तत्र उक्तं बहुलग्रहणात् न इह नाम क्व पाटलानि पुष्पाणि इत्यत्र। ततः साल्वानि मूलानि इति च। तदनन्तरं बाहुलकात् क्वचित् लुक् अपि भवति। नाम अनेन एव वार्तिकेन बहुलग्रहणसामर्थ्यात् लुप् तु भवत्येव, परन्तु क्वचिदन्यदेव इति तत्र बाहुलकार्थं पुरस्कृत्य क्वचित् लुक् अपि भवति इत्यर्थः। अशोकं करवीरम् इति उदाहरणद्वयं तत्र अस्माभिः दृष्टम्। तदनन्तरं
हरितक्यादिभ्यः इति सूत्रम् अस्माभिः आरब्धम्। येभ्यः फलप्रत्ययस्य लुप् स्यात् इति तस्य सूत्रस्य अर्थः दृष्टः। तत्र व्याख्यात्रा अपि अस्य सूत्रस्य अर्थादिकं यद्यपि द्रष्टव्यं वर्तते, अत्र हरितक्यादिशब्दस्य अस्माभिः विग्रहः कृतः आसीत्। पुनश्च हरितक्यादिगणे ये शब्दाः भवन्ति तेषां शब्दानामपि पाठः अस्माभिः कृतः आसीत् गतपाठे। तर्हि हरितक्यादिगणे पठितेभ्यः शब्देभ्यः तत् फलविकारार्थे गम्यमाने तत्र यः प्रत्ययः विधीयते तस्य प्रत्ययस्य लुप् भवति इति अस्य सूत्रस्य अर्थः भवति इति अस्माभिः तत्र दृष्टम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः च एवम् आसीत्। येषां प्रकृतिलिङ्गमेव लुप्तप्रत्ययार्थे अतिदिश्यते न तु प्रकृतिवचनमपि इत्यर्थः इति। एवं खलु, नाम हरितक्यादि गणे पठितानां शब्दानां सा एषा व्यवस्था तत्र उक्ता। समीचीनम् इति एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। समीचीनं। ततः इदानीम् अग्रे अस्माभिः पठनीयं वर्तते। किं कथयति व्याख्याता तत् पश्यामः। जातिङीषन्तः प्रत्ययस्वरेण अन्तोदात्तः हरितकी शब्दः। नमस्य अन्तोदात्तत्वं वर्तते कस्य शब्दस्य? हरितकी शब्दस्य। नाम अत्र तदेव जातेरस्त्रीविषयादयोपधात् इत्यनेन सूत्रेण ङीष् भवति, अतः प्रत्ययस्वरेण अस्य अन्तोदात्तत्वं भवति इति। तच्च अस्माभिः स्वरप्रकरणे पठिष्यते विस्तरेण। अग्रे कथयति, ततः अनुदात्तादित्वात् ऐं, एवं खलु, अनुदात्तादेश्च इत्यनेन ऐं खलु विधीयते। अग्रे कथयति, तस्य फले लुक् इति लुकि प्राप्ते, फले लुक् इत्यनेन लुक् प्राप्तः भवति, लुप् विधीयते केन? एतेन हरितक्यादिभ्यश्च इत्यनेन सूत्रेण। युक्तवत्वात् स्त्रीत्वे, एवं खलु, युक्तोद्भावः यदि कृतः तर्हि स्त्रीलिङ्गमेव भवति। विशेषानुरोधात् बहुवचनम् अतः हरितक्यः इति रूपं तत्र भवति खलु। एतस्य सूत्रस्य विचारेण च अस्माकं विचारारम्भेन तत्र विचारारम्भेण प्राग्दीव्यतीयप्रकरणस्यास्य षष्ठस्य पाठस्यापि आरम्भः अत्र जातः वर्तते। अयं पाठः अहं मन्ये अस्य प्राग्दीव्यतीयप्रकरणस्य अन्तिमः पाठः इदानीम् अस्माभिः आरब्धः वर्तते। अस्तु, तर्हि तत्र किमुक्तं तत्र विशेष्यानुरोधात् बहुवचनम् इति भवति। तत्र उक्तं खलु पूर्वं यत् येषां प्रकृतिलिङ्गम् एव लुप्तप्रत्ययार्थे अतिदिश्यते न तु प्रकृतिवचनमपि। एवं खलु, यदा हरितक्याः फलानि किमुक्तं? हरितक्यः हरितक्याः इत्यत्र यद्यपि स्त्रीलिङ्गम् अङ्गीकुर्मः, परन्तु का विभक्तिः इति चेत् षष्ठी विभक्तिः तत्र वर्तते, परन्तु एकवचनं वर्तते। एवं खलु, तर्हि कुतः हरितकी इति न सिद्धम् इति चेत् तत्र मूले उक्तं खलु, हरितक्यादीनां लिङ्गम् एव प्रकृतिवत् इति पठितं खलु। नाम एतेषां लिङ्गमेव प्रकृतिवत् भवति, वचनं तु प्रकृतिवत् न भवति। तद्बुद्धौ स्थापनीयम्। इदं च वार्तिकम् अस्ति इति व्याख्यात्रा उक्तमासीत्, परन्तु प्रकृते सामान्यवाक्यत्वेन सामान्यवचनत्वेन एव दीक्षितमहोदयः पठितवान् अस्ति।
वार्तिकसङ्ख्यादिपूर्वकं तु निर्देशः अत्र न दृश्यते। ग्रन्थान्तरे कदाचित् निर्देशः भवितुमर्हति, द्रष्टव्यम्, अथवा भाष्यमेव उद्घाट्य द्रष्टव्यम् अस्य वार्तिकस्य सङ्ख्यापरिज्ञानाय भवतु। तर्हि हरितक्याः फलानि हरितक्यः भवति, तर्हि लिङ्गमेव प्रकृतिवत्, न तु वचनं। वचनं तु विशेषणवत्, अतः बहुवचनम् अस्ति। आं, लिङ्गं विशेषणवत् नास्ति, यतः फलानि इति नपुंसकलिङ्गे अस्ति, तद्वत् इदं न इति। समीचीनं। ततः तत्र आम्, इदम् एकम् उदाहरणम् अत्र साधितं वर्तते। अत्र गणे ये अन्ये शब्दाः पठिताः वर्तन्ते तान् शब्दान् स्वीकृत्यापि अस्माभिः तत्र रूपसिद्धिः कर्तुं शक्यते। अग्रे यथा अस्ति कोशातकी, तर्हि कोशातक्याः फलानि कोशातक्यः, नखरञ्जन्याः फलानि अथवा किमपि, पिप्पल्याः फलानि पिप्पल्यः, द्राक्षायाः फलानि द्राक्षाः इति वक्तव्यम् इति एतत् सूत्रगतः विशेषः। अधुना वयं तत्र अग्रिमम् अन्तिमं च सूत्रं प्राग्दीव्यतीयप्रकरणस्यास्य पठामः। तच्च भवति एवं। कंसीयपरशव्य, पुनः वदामि, कंसीयपरशव्ययोर्यञौ लुक्चा, कंसीयपरशव्ययोर्यञौ लुक्चा। प्रकृतसूत्रे तत्र कंसीयपरशव्ययोः इति एकं पदं भवति। तत्र प्रकृते षष्ठीविभक्तिः भवति, षष्ठीविभक्तेः द्विवचनं भवति, द्वितीयं पदं भवति यञौ, प्रथमाविभक्तेः द्विवचनान्तं रूपं भवति, लुक् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। तत्र उच्यते कंसीयश्च परशव्यश्च, कंसीयपरशव्यौ, तयोः कंसीयपरशव्ययोः एवं विग्रहः क्रियते। इतरेतरयोगद्वन्द्वः। ञौ इत्यत्र कथं विग्रहः? ञञ्च अञ्च ञञौ, अत्रापि इतरेतरयोगद्वन्द्वः वर्तते। सम्यक्। प्रकृते तस्य विकारः इत्येन वर्तते, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा। एतानि सर्वाणि अपि सूत्राणि अत्र अनुवर्तन्ते। ततः यथासङ्ख्यमनुदेशः समानम् इति तत्र या परिभाषा वर्तते तस्याः अत्र प्रवृत्तिः ज्ञातव्या। कुतः? यतः कंसीय इति एकः शब्दः, परशव्य इति च अपरः शब्दः, तत्र शब्दद्वयम् अपि च प्रत्ययद्वयमेव तत्र इञ् अपि च ऐ इति प्रत्ययद्वयं च तत्र वर्तते। अतः यथासङ्ख्यत्वं प्रकृते वर्तते। तर्हि सूत्रार्थः कथं ज्ञेयः, व्याख्याता किं कथयति तत् पश्यामः। अस्तु, व्याख्याता अन्यत् वदन्नस्ति, तत् पश्चात् रक्षयामः। मूले पश्यन्तु, सूत्रार्थं कुर्वन्नस्ति ग्रन्थकारः। कंसीयपरशव्यशब्दाभ्यां, नाम कंसीय इत्यस्मात् शब्दात्, परशव्य इत्यस्मात् च शब्दात्, यञौ, ञञ अपि च ऐ इत्येतौ स्तः, नाम एतौ प्रत्ययौ भवतः। छयतोश्च लुकु, अपि च छप् प्रत्ययस्य यत् इति प्रत्ययस्य च तत्र लुक् भवति इति। एवं खलु? तर्हि कंसीय इत्यत्र छप् प्रत्ययः वर्तते, परशव्य इत्यत्र यत् प्रत्ययः वर्तते, नाम कंसीय इति छप् प्रत्ययान्ताद् यञ् प्रत्ययः भवति, परशव्य इति यत् प्रत्ययान्तात्
ऐ प्रत्ययः भवति। कंसि इति यत् प्रत्ययान्तात् ञञ् इति प्रत्ययः भवति। पुनः वदन्नस्मि, परशव्य इत्यस्मात् च ऐ इति प्रत्ययः भवति। अपि च कंसीय इत्यत्र विद्यमानः यः च प्रत्ययः, परशव्य इत्यत्र च विद्यमानः यः यत् प्रत्ययः, तस्य प्रत्ययस्य लुक् भवति, लोपो भवति इत्यर्थः। समीचीनम् इति सूत्रस्य अर्थः वर्तते। तर्हि तत्र उदाह्रियते। प्रथमम् उदाहरणं तत्र ततः अपि पूर्वं व्याख्याता किं कथयति, अत्र यञ्ञयोर्नलुक् विधिवैयर्थ्यात् नाविप्रकृत्योः प्रत्यय अदर्शनस्यैव लुप्त्वात्। नाम तत्र लुक् च इति सूत्रे, मूलसूत्रे उक्तं खलु, कंसीय परशव्ययोर् लुक् च, तर्हि कयोः लुक् इति जिज्ञासा जायते खलु। कंसीय परशव्ययोः वा अथवा ययोः वा इति। तर्हि तत्र उच्यते ययोः तु लुक् न भवति। यदि लुगेव स्यात् तर्हि विधिवैयर्थ्यं स्यात्, विधानमेव व्यर्थं स्यात्। एवं खलु। यथा लुकि सति प्रयोजनान्तरं नास्ति, प्रयोजनान्तराभावे विधानं व्यर्थं स्यात्। एवं किल। तत्र उच्यते नापि प्रकृत्योः, नाम कंसीय अपि च शब्द, कंसीय अपि च परशव्य इत्यनयोः प्रकृत्योः अपि लोपः न भवति। एवं खलु। कुतः? प्रत्यय अदर्शनस्यैव लुप्त्वात्। लुक् नाम कः भवति? लुक् नाम कस्य भवति? प्रत्ययादर्शनस्य, नाम प्रत्ययस्य एव अदर्शनस्य नाम लुक् भवति। प्रकृतेः अदर्शनस्य नाम लुक् तु न भवति इति स्मर्तव्यम्। समीचीनम्। तत्र अग्रे उच्यते अतः परिशेषात् प्रकृत्यैकदेशयोः क्षयतोः इति लभ्यते। एवं खलु। तर्हि प्रकृतिप्रत्ययोः अपि लुक् नाम प्रकृत्योः अपि लुक् न भवति। अर्थात् कंसी इत्यत्र कंस या प्रकृतिः अस्ति, परशव्य इत्यत्र परशु या प्रकृतिः वर्तते, तयोः तु लुक् न भवति। अपि च एतेन सूत्रेण यौ प्रत्ययौ विधीयेते यञ् तयोरपि लुक् न भवति। कुतः? यदि तयोः लुक् स्यात् तर्हि तयोः विधानमेव व्यर्थं स्यात्, निष्प्रयोजकं स्यात्। अतः परिशेषात् प्रकृत्येकदेशयोः क्षयतोरिति लभ्यते। नाम प्रकृतेः, नाम प्रथमा प्रकृतिः का अस्ति? कंसीय। तत्र यः छ प्रत्ययः वर्तते तस्य। द्वितीया प्रकृतिः का वर्तते? परशव्य। नाम सूत्रेण विधीयमानस्य यञ् प्रत्ययस्य कृते तु कंसीय इति छ प्रत्ययान्ता प्रकृतिः भवति खलु। एवमेव ऐं प्रत्ययस्य विधानाय यत् सूत्रेण विधीयमानः वर्तते प्रत्ययः, तस्य कृते तु प्रकृतिः परशव्य इत्येव खलु भवति, वा न वा? तत्र तस्याः प्रकृतेः भूतौ यौ एतौ प्रत्ययौ स्तः। कौ? कंसीय इत्यत्र छ, परशव्य इत्यत्र च यत्, तस्य तयोः लुग् भवति इति अर्थः। तदाह क्षयतोरिति तच्च सूत्रार्थश्च अस्माभिः लिखित एव, पठित एव। तत्रोदाह्रियते। तत्र आदौ कथयति, मूले पश्यन्तु, कंसाय हितं कंसीयम् इत्येवं रीत्या तत्र साध्यते। तस्य विकारः कांस्यं। तर्हि तत्र आदौ कंसाय हितम् इत्यस्मिन् अर्थे कंसशब्दात् प्राक्रीताच्छः इति सूत्रम् अग्रे पठिष्यते। तेन सूत्रेण छ प्रत्ययः भवति। अतः कंस छ स्थाने इ आदेशः, सकारोत्तरवर्जनः अकारस्य लोपः, कंस ईय कंसीय इति रूपं तत्र सिद्धं भवति। ततः तत्र कंसस्य विकारः इत्यस्मिन् अर्थे कंसीयपरशव्ययोर् च एवं खलु इत्यनेन सूत्रेण ञञ् प्रत्ययः भवति। कथयन्नस्ति खलु व्याख्याता, कथयति तस्मै कंसो नाम धातुर्लोहविशेषः तस्मै हितम् इति छः।
एवं कंसः धातुर्लोहविशेषः खलु, नाम कश्चन धातुः वर्तते, तस्य लोहविशेषः कंसः इत्युच्यते, नाम पात्रविशेषः कश्चन भवति, तस्मै हितम् इत्यस्मिन् अर्थे छप् प्रत्ययः भवति इति खलु। तच्च प्राकृतार्थः इत्यत्र पठ्यते, अतः अतः पूर्वं प्राकृतार्थः इत्युक्तम्। अग्रे कथयन्नस्ति कांस्यमिति, नाम कंसीयशब्दाद् ञञ् छस्य लुकि आदिवृद्धौ यस्य चिति इकारलोपः, एवं खलु। यस् तद् ञञ् प्रत्ययः भवति प्रकृतसूत्रेण, केन कंसीयवर्षव्ययोर्लुक्षा त्रिकंसीय ञञ् कंसीय य आदिवृद्धिः छस्य लुकि, छकारस्य लुगपि एतेन सूत्रेण खलु क्रियते। किमवशिष्टं कांस य यस्य चिति इकारलोपः इत्यकारलोपः, सकारोत्तरपदः अकारस्य लोपः सति कांस् अ नैव ञञ् खलु, अ न ञञ्, कांस य ञञः य अवशिष्यते, कांस्य इति रूपं भवति। तदनन्तरं सुप्रत्ययः तस्य स्थाने अं पूर्वरूपादिकं विधाय कांस्यम् इति रूपं सिद्धं भवति, एवं खलु। ततः द्वितीयं रूपं तत्र मूले उच्यते परशवेहितं परशव्यं, तस्य विकारः पारशवः कथयति व्याख्याता, तस्मै हितम् इत्यधिकारे उगवादिभ्यो इति यति, एवं खलु। उगादिभ्यो इत्यनेन यत् प्रत्ययः क्रियते, कस्मात् परशु इति शब्दात्, एवं खलु। अग्रे कथयति ओर्गुणः वान्तविप्रत्ययः इत्यनेन अवादेशः भवति, नाम ओर्गुणः इत्यनेन गुणः यतः लुगपि कर्तव्यः इत्यपि समर्थव्यं, परशव्य अञ् इति खलु स्थितिः भवति। परशव्य अञ् इत्यवस्थायां यतः परशव्य इत्यस्मात् तु अञ् भवति प्रकृतसूत्रेण, अतः परशव्य अञ् यतः लुक् यतः लुक् जातः यदि, तर्हि किम् अवशिष्टं, परशु इति मूलशब्दः एव खलु अवशिष्टः, यः अत्र अस्ति। तर्हि परशु अञ् आदिवृद्धिः पारशु अ, तत्र कथयन्नस्ति व्याख्याता, तदेव परशव्यशब्दात् अञ् अथवा लुकि ओर्गुणे पारशवः, ओर्गुणे इत्यनेन ओर्गुणः क्रियते, पारशो अ अवादेशः पारशुः अ पारशवः, सुप्रत्ययः सस्य विसर्गे सति पारशवः इति रूपं तत्र सिद्धं भवति। कथयति हलस्तद्धितस्य इति तु न इतीत्यनुवृत्तेः इति, नाम हलस्तद्धितस्य इत्यनेन तत्र यकारः यः वर्तते खलु, नाम परशव्य इत्यवस्थायां ततः परतः ऐं प्रत्ययः भवति खलु, तर्हि ऐं सति अकारस्य लोपः भवतु यस्य इति च, तदनन्तरं यकारस्य हलस्तद्धितस्य इत्यनेन लोपः भवतु इति तु वक्तुं न शक्यते। कुतः, तत्र कारणं खलु वदन्नस्ति। यतः कस्तस्य सूत्रार्थः हलः उत्तरस्य तद्धितयकारस्य उपतः भूतस्य लोपः स्यात् इति परे, नाम ईकारः परतः अपेक्षितः, तदैव लोपः भवति, नान्यथा इति तत्र उच्यते। अतः प्रकृते सूत्रेण एव यञः लुक् कर्तव्यः, नाम क्षन्तव्यः यत् इत्यस्य लुक् कर्तव्यः, यः परशव्य इत्यत्र अस्ति। अग्रे कथयति अनापत्यत्वात्, आपत्यस्य तद्धितेनाति इत्यपि लोपः न प्रसज्यते इति भावः, एवं खलु। प्रकृते यः ऐ इति विहितः वर्तते, सः कस्मिन् अर्थे, विकारार्थे खलु, सः तु अपत्यार्थेन विहितः वर्तते। तादृशे अत्र अकारे परतः आपत्यस्य तद्धितेनातित्यनेन अस्य पारशव्य इत्यत्र विद्यमानस्य यकारस्य लोपः कर्तुं न शक्यते भत्वात् अकारलोपानन्तरं। कुतः, यतोहि
अत्र आपत्यार्थकः अयम् ऐ न विहितः वर्तते, अयं तु विकारार्थकः ऐ विहितः वर्तते। अतः अस्य सूत्रस्य अपेक्षा अस्त्येव इत्यर्थः। एवं खलु अग्रे कथयति व्याख्याता इति तद्धितेषु चतुर्थस्य तृतीयपादे प्राग्दीव्यतीयप्रकरणम् इति। प्राग्दीव्यतीयप्रकरणम् अत्र सम्पन्नं भवति। मूले अपि इति तद्धितेषु चतुर्थस्य तृतीयपादे प्राग्दीव्यतीयप्रकरणम् अर्थात् प्राग्दीव्यतीयप्रकरणमपि अत्र सम्पन्नं भवति। चतुर्थस्य पादस्य चतुर्थाध्यायस्य तृतीयः पादः अपि अत्र सम्पन्नो भवति। एवञ्च अस्माभिः चतुर्थाध्यायस्य प्रथमः पादः, द्वितीयः पादः, तृतीयश्चायं पादः समापितः, पठितः। तर्हि मित्राणि, अत्रैव तत्र तद्धितानां तद्धितेषु प्राग्दीव्यतीयप्रकरणम् अपि परिसम्पन्नं भवति। अपि च अस्य अन्तिमः पाठः एषः, षष्ठः पाठः अपि अत्रैव सम्पन्नः भवति। महत्प्रकरणं तु इदं नासीत्, परन्तु ये विचाराः शब्दान् वाख्यानपरकाः ये विचाराः, ते तु सर्वेपि अस्माकं कृते महत्त्वं भजन्ते एव। सः विचारः लघुः भवतु वा महान् भवतु, अथवा तत्र नाम कश्चन अल्पः एव विषयः भवतु अथवा अधिकः विषयः भवतु, सर्वविधोऽपि विचारः सः अस्माभिः व्याकरणस्य जिज्ञासुभिः नितान्तं श्रोतव्यः। तत्र नितान्तञ्च अस्माभिः सर्वत्रापि श्रद्धावद्भिः प्रवर्तितव्यम्। एवञ्च अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तर्हि षष्ठः पाठः एषः अन्तिमः तत्र प्रकरणसमाप्तिपूर्वकं समाप्तः। अग्रिमे पाठे अग्रिमं विनूतनं प्रकरणम् आदाय पुनः वयम् उपस्थिताः भवामः। अस्य पाठस्य, अस्य प्रकरणस्य च अत्रैव उपसंहरणं कृतम् इति शं तत्र सर्वेभ्यः श्रोतृभ्यः नमः। पुनश्च मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।